एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। अथ श्रीमहागणपतिसहस्रनामस्तोत्रम्। व्यास उवाच कथं नाम्नां सहस्रं तं गणेश उपदिष्टवान् शिवदं तन्ममाचक्ष्व लोकानुग्रहतत्पर। ब्रह्मोवाच देव एवं पुरारादिः पुरत्रयदयोद्यमे अनर्चनाद्गणेशस्य जातो विघ्नाकुलः किल। मनसा स विनिर्धार्य ददृशे विघ्नकारणात् महागणपतिं भक्त्या समभ्यर्च्य यथा विधि विघ्नप्रशमनोपायम् अपृच्छत् अपराजितः। सन्तुष्टः पूजया शम्भोर्महागणपतिः स्वयम् सर्वविघ्नप्रशमनम् सर्वकामफलप्रदम्। ततस्तस्मै स्वकम् नाम्नाम् सहस्रमिदमब्रवीत्। अस्य श्रीमहागणपतिसहस्रनामस्तोत्रमालामन्त्रस्य महागणेशऋषिः अनुष्टुप् छन्दः। महागणपतिर्देवता गं बीजम् हुं शक्तिः स्वाहा कीलकम् चतुर्विधपुरुषार्थसिद्ध्यर्थे जपे विनियोगः। ॐ गां अङ्गुष्ठाभ्यां नमः। ॐ गीं तर्जनेभ्यां नमः। ॐ गूं मध्यमाभ्यां नमः। अनामिकाभ्यां नमः। ॐ गौं गणिष्ठिकाभ्यां नमः। ॐ गः करतलकरपृष्ठाभ्यां नमः। ॐ गां हृदयाय नमः। ॐ गीं शिरसे स्वाहा। षट् ॐ गैं कवचाय हुम्। ॐ गौं नेत्रत्रयाय वौषट्। ॐ गः अस्त्राय फट्। ध्यानम् हस्तीन्द्राननमिन्दुचूडमरुणच्छायं त्रिनेत्रान्वितम् आश्लिष्टम् प्रियया सपद्मकरया स्वाङ्गस्थया सन्ततम्। बीजापूरगदा धनुस्त्रिशिखयुच्चक्राब्जपाशोत्पल व्रीह्यग्रस्वविशालरत्नकलशान् हस्तैर्वहन्तम् भजे। गण्डपालीगलद्दानपूरलालसमानसान् द्विरेफान् कर्णतालाभ्याम् वारयन्तम् मुहुर्मुहुः। कराग्रधृतमाणिक्यकुम्भवक्त्रविनिर्गतैः रत्नवर्षैः प्रीणयन्तम् साधकान्मदविह्वलम्। माणिक्यमुकुटोपेतम् सर्वाभरणभूषितम् पञ्चभक्त्रोदशभुजो भालचन्द्रशशिप्रभः। मुण्डमालसर्पभूषो मुकुटाङ्गदभूषणः। अग्न्यर्कशशिनोभाभिस्थिरस्कुर्वन् दशायुधः। ॐ गणेश
गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदंष्ट्रो वक्रतुण्डो गजवक्त्रो महोदरः लम्बोदरो धूम्रवर्णो विकटो विघ्ननायकः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः भीमप्रमोद आमोदः सुरानन्दो मदोत्कटः हेरम्बः शम्बरः शम्भुर्लम्बकर्णो महाबलः नन्दनो लम्पटो भेरुर्मेघनादो गणञ्जयः विनायको विरूपाक्षो धीरशूरो वरप्रदः महागणपतिर्बुद्धिः प्रियः क्षिप्रप्रसादनः सच्चिदानन्दमूर्ति पाय दाखवियाम दाखवियाम आरती तुकाराम निरोगी दे।